इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रशासनेन सूचितं यत् 85,000 जनाः प्रायः तृतीय चरणात्मकेन सूच्यौषध वितरणाभियानेन ह्यः लाभान्विताः अभवन्। रक्षामन्त्री राजनाथ सिंहः पुनरुक्तवान् यत् सशस्त्र सैन्यबलैः नागरिक प्रशासनस्य सर्वा आवश्यकी सहायता कर्तव्या। कोविड महामारीं विरुध्य राष्ट्रं दृढीकर्तुं समुद्र सेतु द्वितीयम् इति अभियानान्तर्गतं भारतीय नौसैन्यबलस्य 7 कोताः अभिनियोजिताः। रूसदेशीय स्पुतनिक बी इति सूच्यौषधस्य प्रथमक्षेपः गतदिने भारतेन सम्प्राप्तः। सीबीएसई इति केन्द्रीय माध्यमिक शिक्षा संघेन वर्षेस्मिन् दशमी कक्षायाः परिणामाः जून मासस्य 20 तालिकायां घोषयिष्यन्ते। अपि च सद्यः सम्पन्नस्य विभिन्नानां 5 राज्यानां नैर्वाचनिक मतगणना निर्णायक रूपम् अधिगच्छति। प्रियाः श्रोतारः, कोविड 19 इत्यस्याः संक्रमणे वृद्धिः पुनः जायते। एतदर्थं निवेद्यते यत् असावधानतायाः आचरणं मा व्यवहरन्तु। सममेव 18 वर्षात् अधिकवयीयाः सर्वे जनाः सूच्यौषधं स्वीकुर्वन्तु। उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताश्च भवन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विशदीकृत्य। प्रशासनेन सूचितं यत् 99,500,000 जनाः तृतीय चरणात्मकं सूच्यौषध वितरणाभियानेन ह्यः लाभान्विताः अभवन्। अस्मिन् चरणे 18 वर्षतोऽधिकवयोमितेभ्यः सर्वेभ्यः जनेभ्यः कोविड सूच्यौषधं प्रदीयमानं वर्तते। एतदर्थं गतमासस्य 28 दिनांकात् पञ्जीकरण प्रक्रिया समारब्धा आसीत्। साम्प्रतं यावत् 66,15,000,000 जनैः सूच्यौषधं सम्प्राप्तम्। केन्द्रसर्वकारः राज्यैः केन्द्रशासित प्रदेशैश्च सह मिलित्वा पञ्चसूत्रात्मकं कोरोना महामारीं विरुध्य कार्यं समाचरति, यस्मिन् सुरक्षा सम्बद्ध सावधानतायां नियन्त्रणे प्रबन्धने च अवधानं वर्तते। पञ्चसूत्रात्मकेऽस्मिन् कार्ये सूच्यौषध वितरणाभियानं पप्रथमं अंगमस्ति। सीबीएसई इति केन्द्रीय माध्यमिक शिक्षा संघेन वर्षेस्मिन् दशमी कक्षायाः परिणामः जून मासस्य 20 तालिकायां घोषिष्यते। एकेन प्रपत्र माध्यमेन संघेन परिणाम पद्धतिः, अंक विभाजनानि च कथं विधास्यते इति स्पष्टीकृतम्। बोर्ड इत्याख्यस्य संघस्य एकेन अधिकारिण आन्तर्जालिक सन्देशेन निगदितं यत् सर्वे विद्यालयाः निर्धारित मानदण्डानुसारि छात्राणां मूल्यांकनं विधाय जून मासस्य 5 तालिकां यावत् प्रेषयेयुः। तदनुसारं परिणामाः प्रकाशिताः भविष्यन्ति। कोरोना कारणेन अस्य वर्षस्य परीक्षाः निरस्तीकृताः सन्ति। रक्षामन्त्री राजनाथ सिंहः पुनरुक्तवान् यत् सशस्त्र सैन्यबलैः नागरिक प्रशासनस्य सर्वा आवश्यकी सहायता कर्तव्या। सममेव रक्षामन्त्रिणा रक्षामन्त्रालयस्य 3 सैन्यबलानां च अधिकारिणः निर्दिष्टाः यत् ते विभिन्नानां कृत उपायानां प्रगतेः अपि अवेक्षणं कुर्वन्तु। श्रीमता सिंहेन इमे विचाराः सशस्त्र सैन्यबलानां रक्षामन्त्रालयस्य च दृश्य श्रव्य माध्यमेन जाते समीक्षोपवेशने प्रकटिताः आसन्। अस्य उपवेशनस्य प्रमुख प्रयोजनं कोविड महामारीं विरुध्य भारतं दृढीकर्तुम् आसीत्। अत्र रक्षामन्त्रिणा संसूचितं यत् विशेषैः उपायैः प्रायशः 600 अतिरिक्ताः चिकित्सकाः भारतीय नौसैन्यबलैः विभिन्न चिकित्सालयेषु सहायतार्थं सज्जीकृताः। 200 सहायक परिचारिकाः नियुक्ताश्च सन्ति। उपवेशने रक्षामन्त्री प्रतिपादितवान् यत् डीआरडीओ इत्यनेन संघटनेन लखनऊ नगरे 500 शय्यायुतानां क्षमतायाः चिकित्सालयस्य संस्थापना कृता अस्ति। आगामिषु द्वित्रेषु दिनेषु उपयोगार्थम् असौ चिकित्सालयः सिद्धः भविष्यति। भारतीय रेलवे इति रेलमन्त्रालयेन सूचितं यत् अद्य ऑक्सीजन एक्सप्रेस इत्याख्यं रेलयानं हरियाणा, तेलंगाना, उत्तरप्रदेश, मध्यप्रदेश राज्येषु 50-200 टनपरिमितं प्राणवायुः प्रापयति। राज्येषु प्राणवायोः आपूर्तिगतिविधिः द्रुततरं कुर्वन् रेलयानमाध्यमेन साम्प्रतं यावत् विभिन्न राज्येभ्यः 650 टैंकर साहाय्येन 13,800 टनपरिमितं चिकित्सीय प्राणवायुः प्रापितम्।
प्रियाः श्रोतारः संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय चरिष्णुतन्त्रे अपि श्रुतिगम्यो भविष्यति। प्रधानमंत्री कार्यालयेन स्वास्थ्य मंत्रालयं निर्दिष्टं यत् पीएम केयर्स इति कोषेन क्रीताः सार्धैकशतं वेंटिलेटर युतशय्याः दिल्लीस्थे सरदार पटेल कोविड उपचार केन्द्रे उपलब्धीकुर्युः। अवधेयास्पदमस्ति यत् अस्य उपचार केन्द्रस्य संचालनं आईटीबीपी इति अर्धसैनिक बलस्य दिल्ली सर्वकारस्य च समवायाभ्यां क्रियते। कोविड महामारीं विरुध्य राष्ट्रं दृढ़ीकर्तुं समुद्रसेतु द्वितीयम् इति अभियानं प्रवर्तते। अस्मिन् अभियाने प्राणवायुयुतानि क्रायोजेनिक धारकानि सम्बद्ध चिकित्सकीय उपकरणानि च भारतं आनेतुं भारतीय नौसैन्यबलस्य सप्तपोताः अभिनियोजिताः। एतेषु पोतेषु आईएनएस कोलकाता, कोच्चिः, तलवारः, तवरः, त्रिकण्डः, जलाशयः, ऐरावतः च सम्मिलिताः सन्ति। एषु आईएनएस तलवार इति पोतः चत्वारिंशत् मेट्रिक टन परिमितस्य तरल चिकित्सीय प्राणवायुम् आदाय स्वदेशाय प्रस्थितः अस्ति। रूसदेशे निर्मितस्य स्पुतनिक बी इति सूच्यौषधस्य प्रथमक्षेपः गतदिने सायं हैदराबाद नगरे समवाप्तः। प्रथमे क्षेपे सार्धैकलक्षं सूच्यौषधानि भारतेन सम्प्राप्तानि। देशे कोरोना संक्रमणं रोद्धुम् इदं तृतीयं सूच्यौषधम् अस्ति। ध्यातव्यम् अस्ति यत् सद्यः एव भारतस्य औषधि महानियन्त्रकेन अस्य सूच्यौषधस्य आपत्कालिक प्रयोगार्थं स्वीकृतिः प्रदत्ता आसीत्। केन्द्रशासित प्रदेश पुदुच्चेरी सहित पञ्चराज्येषु विधानसभा निर्वाचनानां मतगणनाः प्रवर्तन्ते। चतुर्वादनं यावत् पश्चिम बंगाल राज्ये तृणमूल कांग्रेस इति दलं, असम राज्ये बीजेपी इति दलं, केरले एलडीए इति दलं, तमिलनाडु राज्ये डीएमके इति दलं, अपि च केन्द्रशासित प्रदेशे पुदुच्चेर्यां एनडीए इति दलानां संघः प्राप्त परिणामानुसारि सर्वश्रेष्ठ प्रदर्शनं कुर्वन्तः सन्ति। नैर्णायिकस्य परिणामस्य सम्प्रत्यपि प्रतीक्षा वर्तते। कांग्रेस दलनेत्रा राहुल गांधिना देशे कोविड महामार्याः मोचनोपायम् आलक्ष्य सर्वकारस्य आलोचना अस्ति विहिता। एकस्मै वार्ता संघाय प्रदत्ते साक्षात्कारे राहुलेन उक्तं यत् कोविड स्थिति विषये वैज्ञानिकैः सह प्रारम्भिकानां संकेतादीनामपि सर्वकारेण उपेक्षा कृता। तेनोक्तं यत् कांग्रेस दलं कोरोना विषाणुना सह क्रियमाण संघर्षे सर्वकारेण सह सम्मिल्य कार्यं कर्तुमिच्छति। लालघाटी गुफा मन्दिरस्थस्य शासकीय रामानन्द संस्कृत महाविद्यालयस्य संरक्षकः महन्तः श्री चन्द्रमादासः ह्यः अपराह्णे पञ्चत्वमुपगतः। सहस्रशः संस्कृतच्छात्राः शोकसंवेदनां प्रकटितवन्तः। तत्र तस्यैव प्राक्तनच्छात्रस्य विजयदासस्य पदारोहणस्य आशा च बलवती अस्ति। अन्ते च क्रीडा वार्तायाम्, आईपीएल क्रिकेट स्पर्धायाम् अद्य सायं सार्धत्रिवादनतः नवदिल्ल्यां राजस्थान रॉयल्स दलस्य संघट्टः सनराइजर्स हैदराबाद दलेन साकं प्रचलन् अस्ति। अपरत्र सार्धसप्तवादनतश्च पंजाब किंग्स दलस्य संघट्टः दिल्ली कैपिटल दलेन साकं भविष्यति। अन्ते मुख्यवार्ताः पुनरेकवारम्। प्रशासनेन संसूचितं यत् 85,000 जनाः प्रायः तृतीय चरणात्मकेन सूच्यौषध वितरणाभियानेन ह्यः लाभान्विताः अभवन्। रक्षामन्त्री राजनाथ सिंहः पुनः उक्तवान् यत् सशस्त्र सैन्यबलैः नागरिक प्रशासनस्य सर्वा आवश्यकी सहायता कर्तव्या। कोविड महामारीं विरुध्य राष्ट्रं दृढ़ीकर्तुं समुद्रसेतु द्वितीयम् इति अभियानान्तर्गतं भारतीय नौसैन्य बलस्य सप्तपोताः अभिनियोजिताः। रूसदेशीय स्पुतनिक वी इति सूच्यौषधस्य प्रथमक्षेपः गतदिने भारतेन सम्प्राप्तः। सीबीएसई इति केन्द्रीय माध्यमिक शिक्षा संघेन वर्षेस्मिन् दशमी कक्षायाः परिणामाः जून मासस्य 20 तालिकायां घोषिष्यन्ते। अपि च सद्यः सम्पन्निस्य विभिन्नानां पञ्चराज्यानां नैर्वाचनिक मतगणना निर्णायकं रूपम् अधिगच्छति इति वार्ताः।